श्रीमच्छङ्करभगवत्पादरचितं शिवपञ्चाक्षरनक्षत्रमालास्तोत्रम् श्रीमदात्मने गुणैकसिन्धवे नमः शिवाय धामलेशधूतकोकबन्धवे नमः शिवाय नामशेषितानमद्भवान्धवे नमः शिवाय पामरेतरप्रधानबन्धवे नमः शिवाय काल भीत विप्रभाल पाते नम शिवाय शूल भिन्न दुष्ट दक्षाते नम शिवाय मूल कारणा काल कालते नम शिवाय पालाधुना दयाल बायु मुख्य दान हेतव नम शिवाय दुष्ट दैत्यवंशूमकेतव नम शिवाय सृष्टिरक्षणाय धर्मसेतवे नमः शिवाय अष्टमूर्तये वृषेन्द्रकेतवे नमः शिवाय आपदद्रिभेदटङ्कहस्तते नमः शिवाय पापहारि दिव्यसिन्धुमस्तते नमः शिवाय पाददारिणे लसन्नमस्तते नमः शिवाय शापदोषखण्डनप्रशस्तते नमः शिवाय व्योमकेशदिव्यभव्यरूपते नमः शिवाय हेममेदिनीधरेन्द्रचापते नमः शिवाय नाममात्रदग्धसर्वपापते नमः शिवाय कामनैकतानहृद्दुरापते नमः शिवाय ब्रह्ममस्तकावलीनबद्धते नमः शिवाय नमः शिवाय ब्रह्मणे प्रतीतवेदपद्धते नमः शिवाय जिह्मकालदेहादत्तपद्धते नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय सामगानजायमानशर्मणे नमः शिवाय हेमकान्तिचाकचक्यबर्मणे नमः शिवाय सामजासुराङ्गलब्धचर्मणे नमः शिवाय जन्म मृत्यु हारिणे नम शिवाय चिन्मयकूपेहधारिणे नम शिवाय मन्मनोरथावूर्तििणे नम शिवाय सन्मनोगताय काम वैरिणे नम शिवाय यक्षजंधवे दयाले नम शिवाय दक्षणिशोभ कांचनाल नम शिवाय पक्षिराजवाहृयालवे नम शिवाय तालवे नम शिवाय दक्षस्तनिष्ठ जातवेदसे नम शिवाय अक्षरात्मने न मद्बिडौजसे नम शिवाय दीक्षित प्रकाशितात्मतेजसे नम शिवाय उक्षराजवाहते सतांगते नम शिवाय राजता चलेन्द्र सावासी नम शिवाय राजमितमंदि नम शिवाय राजकोरकावतंसि नम शिवाय राजशिने नम शिवाय दीनमानलिका मधे न नम शिवाय सूनबाणदारहत्शान वे नम शिवाय स्वानुरागभक्तरत्नसानवे नमः शिवाय दानवान्धकारचण्डभानवे नमः शिवाय सर्वमङ्गलाकुचाग्रशायिने नमः शिवाय सर्वदेवतागणातिशायिने नमः शिवाय पूर्वदेवनाशसंविधायिने नमः शिवाय सर्वमन्मनोजभङ्गदायिने नमः शिवाय तोकभक्तितोऽपि भक्तपोषिणे नमः शिवाय माकरन्दसारवर्षिभाषिणे नमः शिवाय एकबिल्वदानतोऽपि तोषिणे नमः शिवाय नैकजन्मपापजालशोषिणे नमः शिवाय सर्वजीवरक्षणैकशीलिने नमः शिवाय पार्वतीप्रियाय भक्तपालिने नमः शिवाय दुर्विदग्धदैत्यसैन्यधारिणे नमः शिवाय शर्वरीषधारिणे कपालिने नमः शिवाय पाहि मामु नमः शिवाय देहि मे वंसितादृगेहते नमः शिवाय मोहितर्षिकामिनी समूहते नमः शिवाय स्वेहितप्रसन्नकामदोहते नमः शिवाय मङ्गलप्रदाय गोतुरङ्गते नमः शिवाय गङ्गयातरङ्गितोत्तमाङ्गते नमः शिवाय सङ्गरप्रवृत्तवैरिभङ्गते नमः शिवाय अङ्गजारये करे कुरङ्गते नमः शिवाय नमः शिवाय आहिताग्निपालकोक्षकेतवे नमः शिवाय रौप्य धातवे नम शिवाय गेहदुखपुंजधूमक नम शिवाय त्र्यक्ष दीन कटाक्षते नम शिवाय दक्ष सन्तुनाश दक्ष नम शिवाय वृक्षराज भापक्ष नम शिवाय रक्ष मपन्न रक्षते नम शिवाय न्यकुपाण शिवंकय नम शिवाय सकटाधिर्णकिंकराय ते नम शिवाय कंकषिताभयकराय ते नम शिवाय पंकजाननाय शंकराय ते नम शिवाय कर्म पाशनाशनीलकंठते नम शिवाय शर्मदाय नर्यस्मक नम शिवाय निर्ममर्षिसेवितोपकंठते सेवितोपकण्ठते नमः शिवाय कुर्महे न तीर्नमद्विकुण्ठते नमः शिवाय विष्टपाधिपाय नम्र नमः शिवाय शिष्टविप्रहृद्गुहाचरिष्णवे नमः शिवाय इष्टवस्तु नित्यतुष्टजिष्णवे नमः शिवाय कष्टनाशनाय लोकजिष्णवे नमः शिवाय सुप्रभावते नम शिवाय रक्षण स्वभावते नम शिवाय स्व्रकाशनस्तूलाु नम शिवाय विप्रडिभदर्शिताद्रभाव नम शिवाय सेवकाय मे मृ प्रसीदते नम शिवाय भावलभ्यतावक प्रसादते नम शिवाय पाकाक्ष पूज्य पाद नम शिवाय नमः शिवाय से मुक्ति दिव्य भोगदायिने नमः शिवाय शक्ति प्रपंच भागिने नमः शिवाय संकटापहार योगिने नमः शिवाय युक्तसन्म सरोज शिवाय अन्तकान्तकाय पापहारिणे नमः शिवाय शान्तमाय दान्तिचर्मधारिणे नमः शिवाय सन्तताश्रितव्यथाविधारिणे नमः शिवाय जन्तुतातनित्यसौख्यकारिणे नमः शिवाय शूलिने नमो नमः कपालिने नमः शिवाय पालिने विरिञ्चितुण्डमालिने नमः शिवाय लीलिने विशेषरुण्डमालिने नमः शिवाय शीलिने नमः प्रपुण्यशालिने नमः शिवाय शिवपञ्चाक्षरमुद्रां चतुष्पदोल्लासपद्यमणिघटितां नक्षत्रमालिकामिह दधदुपकण्ठं नरो भवेत् सोमः इति श्रीमत्परमहंसपरिव्राजकाचार्याणां श्रीगोविन्दभगवत्पूज्यपादशिष्याणां శ్రీమచ్చంకర శివపంచాక్షర శివ స్తోత్రం సంపూర్ణం